प्रार्थनया वयम् आरम्भं कुर्मः। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करः प्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। शुक्लां ब्रह्मविचारसार परमाम् आद्याय जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदां जाड्यान्धकारापहाम्। हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। वागर्थाविव सम्पृक्तौ वागर्थः प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ पार्वती परमेश्वरौ। नमस्सर्वेभ्यः। अद्य चतुर्विंशतितमः वर्गः। वर्गम् आगतानां सर्वेषां स्वागतं करोमि। सम्प्रति महाकवेः कालिदासस्य रघुवंशमहाकाव्यस्य प्रथमसर्गस्य अध्ययनं प्रचलति। एतावत्पर्यन्तं 50 श्लोकानाम् अध्ययनम् अभवत्। रघुवंशे समुत्पन्नानां राज्ञानां वर्णनं कविः करोति। अद्य वयम् अधीतानां श्लोकानां साररूपेण पुनरावर्तनं कुर्मः। अनन्तरम् अद्यतन श्लोकद्वयं वा त्रयं वा स्वीकुर्मः। रघुवंश महाकाव्यस्य आरंभे महाकविः कालिदासः नमस्काररूपं मङ्गलं करोति। वागर्थाविव सम्पृक्तौ अनेन श्लोकेन उमामहेश्वरौ प्रणमति। अनन्तरं श्लोकद्वयेन रघुवंशवर्णनेन स्वस्य सामर्थ्यमपि प्रतिपादयति। क्वसूर्यप्रभवो वंशः क्वचाल्पविषया मतिः पुनः मन्दः कवियशः प्रार्थी गमिष्यामुपहास्यताम् इति एतद्वयं श्लोकेन महाकाव्यस्य रचनायां स्वसामर्थ्यं कथयति। अनन्तरं पञ्चभिः श्लोकैः कविः रघुराज्ञां गुणान् वर्णयति। सोऽहम् आजन्मशुद्धानाम् आफलोदयकर्मणाम् आसमुद्रक्षितीशानां यथा विधिहुताग्नीनां यथा कामार्चितार्थिनां त्यागाय संभृतार्थानां सत्याय मितभाषिणां यशसे विजिगीषूणाम् एतैः विशेषणैः कविः रघुराज्ञः वर्णयति। एतस्मिन् पवित्रवंशे ततोपि पवित्रतरस्य दिलीपस्य जन्म अभवत्। सुन्दरैः पदैः कविना दिलीपः वर्णितः। रूढोरस्को वृषस्कन्धः शालप्रांशुर्महाभुजः साक्षात् क्षत्रियत्वं जन्मगृहीतं किम् इति कविः कल्पयति। दिलीपस्य यथा बाहुबलम् आसीत् तथैव तस्य प्रज्ञा अपि आसीत्। सर्वाः विद्याः तेन अधीताः। सर्वेषां शास्त्राणाम् अध्ययनं तेन कृतम्। यथा आकारः तथा प्रज्ञा। दिलीपः आकारसदृशः प्रज्ञः आसीत् इति कविः कथयति। तस्मिन् दिलीपे धीमगुणः अपि आसन्, कान्तगुणः अपि आसन्। सः अदृश्य अपि आसीत्, अभिगम्य अपि आसीत्। तस्य सेनायाः आवश्यकता अपि नासीत्। केवलं तस्य बुद्धिः तथा बाहुबलम् एव अलम्। परस्परं विरुद्धानां गुणानां दिलीपे साहचर्यं वर्णयति कविः। ज्ञाने मौनं, क्षमाक्षक्तौ, त्यागे श्लाघा विपर्ययः तस्मिन् विरुद्धगुणाः अपि सोदराः इव आसन्। यौवनसम्पन्नः अपि विषयादिषु अनासक्तः, विद्यापारङ्गतः, धर्मतत्परः दिलीपः वयसा वृद्धावस्थां विना ज्ञानेन वृद्धः आसीत्।
सः प्रजाः पुत्रवत् पालयति। सः लोकमर्यादाय रक्षणाय अपराधिनां कृते दण्डं विदधाति स्म। तस्य अर्थकामौ धर्मानुसारणम् एव आस्ताम् इति वर्णयति कविः। तस्य राज्ये तस्करता केवलं शब्दमात्रम् एव अवर्तत। अतः तस्य यशः अन्यराजानः न प्राप्तुं शक्तवन्तः। दिलीपस्य सर्वे गुणाः परेषां कृते एव आसन् इति कविः कथयति। एतादृशस्य दिलीपस्य सुदक्षिणा नाम्ना मगधवंशजा पत्नी आसीत्। सा तस्याः नामानुवर्तिनी, यथा नाम तथा गुणः। पत्युः इच्छानुसारिणी सा दिलीपस्य पत्नीषु पट्टमहिषी आसीत्। परन्तु तयोः दम्पत्योः पुत्रः नासीत्। अनेन दिलीपः सर्वदा चिन्तामग्नः आसीत्। केन उपायेन पुत्रप्राप्तिः भवेत् इति ज्ञातुं स कुलगुरोः वसिष्ठस्य आश्रमं गन्तुम् इष्टवान्। ब्रह्माणं सम्पूज्य सपत्नीकः स दिलीपः सः कुलगुरोः वसिष्ठस्य आश्रमं प्रति गन्तुम् इष्टवान्। तयोः गमनं कविना चितैः पदैः निरूपितमस्ति। तस्मिन् समये शालनिर्यासगन्धिभिः पवनयुक् वाति, रथस्य घोषं श्रुत्वा मयूराः कथं सम्भ्रान्ताः सन्त केकारव कुर्वन्ति, मृगमिथुनानि रथस्य मार्गे समीपे एव तिष्ठन्ति, दूरं न गच्छन्ति, आकाशे सारसाः पङ्क्तिबद्धाः सन्तः डयन्ते, सुरभियुक्तः दिशानुकूलं पवनः वाति, मार्गे आगतानां तडागेषु कमलानां सुगन्धियुक्तवायुः जिघ्रन्तौ तौ दम्पती गच्छतः। मार्गे केवलं वनानि नासन्, परन्तु ग्रामाः अपि आसन्। तेषु ग्रामेषु विद्यमानासु यज्ञशालासु पूजाविधिं कृत्वा विप्रेभ्यः सम्माननं कृत्वा तेषां सफलान् आशीर्वादान् गृहीत्वा तौ दम्पती अग्रे वसिष्ठस्य आश्रमं प्रति गतवन्तौ। ग्रामेषु सामान्यजनाः राज्ञे उपहारं दातुं सद्य निर्मितं घृतं नवनीतं वा स्वीकृत्य समागताः। तान् सर्वान् वन्यवृक्षाणां नामानि पृच्छन्तौ तौ दम्पती ऋषेः आश्रमस्य समीपम् आगतवन्तौ। इदानीं दिलीपः आश्रमं प्रति प्राप्तवन्तः। आश्रमस्य चित्रं बहु सम्यक् रूपेण कविना उचितैः पदैः चित्रितम् अस्ति। आश्रमे प्राप्ते सति तौ दम्पती अन्यवनात् आगतान् तपस्विनः पश्यतः। तेषां हस्तेषु पुष्पाणि, काष्ठानि, फलानि, समिधाः च आसन्। यतो हि ते तपस्विनः अग्नेः उपासकाः आसन्, यज्ञे प्रज्वलितः अग्निः अदृश्य सन् तेषां स्वागतं करोति इति प्रतिभाति। आश्रमे मृगाः अपि आसन्। ते मृगाः कुटजद्वाराणि अवरुद्ध्य निवारधानं प्राप्यते इति विचिन्त्य कुटजसमीपे एव तिष्ठन्तः आसन्। प्रतिदिने ते मृगाः ऋषिपत्नीभ्यः धान्यं प्राप्नुवन्ति, अतः अद्यापि ते द्वारम् आगत्य तिष्ठन्ति। एतावत् पर्यन्तं जायमाना कथा साररूपेण अस्माभिः दृष्टा। अधुना श्लोकद्वयं त्रयं वा यथा समयः भवति वयं स्वीकर्तुं शक्नुमः। अद्य वयम् 51तम श्लोकात् वयम् आरम्भं कुर्मः। यावत् समयः भवति तावत् वयं पठनं कुर्मः। अहं शेर् करोमि। द्रष्टुं शक्नुवन्ति वा सर्वे? आं महोदय। अस्तु।
इदानीं किं दृश्यमस्ति, दिलीप सुदक्षिणा दिलीपौ आश्रमं समीपम् आगतवन्तौ। आदौ ऋषिकुमारः आसन् समितहस्ताः, तौ दम्पती पश्यतः। अनन्तरं तस्मिन् आश्रमे मृगाः सन्ति, ते अपि तान् अपि दम्पती पश्यतः। अनन्तरं ऋषिकन्याः अपि आसन् तस्मिन् आश्रमे। ताः किं कुर्वन्ति इति कविः श्लोकेन वदति। सेकान्ते मुनिकन्याभिस्तत्क्षणोज्झितवृक्षकम् विश्वासाय विहङ्गानामालवालाम्बुपायिनाम्। सेकान्ते मुनिकन्याभिस्तत्क्षणोज्झितवृक्षकम् विश्वासाय विहङ्गानामालवालाम्बुपायिनाम्। सेचनं कुर्वन्ति। ये लघुवृक्षकाः सन्ति, लघुवृक्षाः सन्ति, तस्य जलं दास्यति ते लघुबालाः। सेचनस्य अन्ते तत्र जलं तिष्ठन्ति एव। लघुवृक्षकाः सन्ति, तस्य परितः किञ्चित् गाधः अस्ति, लघुगाधः अस्ति, तस्मिन् जलं तिष्ठति। यथा वयं गाधः न कुर्मः चेत् जलं अपि वहति, तत्र न तिष्ठति। यथा ऋषिकन्याः जलं ददाति, तस्मिन् क्षणे एव तस्मात् वृक्षात् अपगच्छति। किमिति चेत् तस्मात् खादात् यत् जलम् अस्ति तं पातुं लघु खगाः अपि आगच्छन्ति। ये खगाः पक्षिणः सन्ति ते न बिभेयुः इति धिया ते दूरं गच्छन्ति। अतः बहु सम्यक् रीत्या दृश्यम् अस्माकं समीपे सक्षमं कृतवान् कविः। वयं तस्य पुनः एकवारं श्लोकस्य पारायणं कुर्मः। सेकान्ते मुनिकन्याभिस्तत्क्षणोज्झितवृक्षकम् विश्वासाय विहङ्गानाम् आलवालाम्बुपायिनाम्। पदच्छेदः दक्षा भगिनी कृपया करोति वा? मया लिखितमस्ति अत्र। नमो नमः भगवान्। नमो नमः। सेकान्ते मुनिकन्याभिः तत्क्षणोज्झितवृक्षकम् विश्वासाय विहङ्गानाम् आलवालाम्बुपायिनाम् समस्त पदमस्ति। आलवालाम्बुपायिनाम् एतेषु पदेषु सन्धिः अस्ति वा? एकान्ते न सेकान्ते समस्तपदमस्ति। समस्तपदमस्ति। मुनिकन्याभिः विसर्गस्य सकार भवति, आदेश भवति। उत्तमम्। तत्क्षण समस्तपदमस्ति। तत्क्षणोज्झितवृक्षकं समस्तपदमस्ति। विश्वासाय, परन्तु तत्र सन्धि भवति न? तत्क्षण उञ्झित न तत्क्षणोज्झितवृक्षकं समस्तपदमस्ति। तस्मिन् पदे सन्धि भवति। तत्क्षण उज्झित सन्धि भवति, परन्तु इति समस्तपदमस्ति। जस्वसन्धि अपि अस्ति। कुत्र जस्वसन्धि कुत्र अस्ति? मुनिकन्याभिः तत्क्षण विसर्गस्य तत्क्षणः विसर्गस्य सकार इति भवती उक्तवती खलु? आमाम्। तत्क्षण उज्झित
का सन्धि भवेत् तत्र? तत्र तत्र विसर्गस्य ओकारः भवति, उकारादेशः भवति, गुणसन्धि भवति। गुणसन्धिः। उत्तमम्। आम्। अकार उकारस्य मेलनेन भवस्य। ओकारः हा। भवति। ओकारः भवति। विश्वासाय विहङ्गानाम् विश्वासाय आल विहङ्गानामाल् विहङ्गानां ध्यानेन पश्यन्तु। समस्तपदमस्ति। विहङ्गानाम् आलवालाम्बुपायिनाम् आलवालाम्बुपायिनाम् वालामुपायिनाम् आलवालाम्बुपायिनाम्। अत्र पश्यतु, पदच्छेद मया लिखितम् अस्ति। विहङ्गानाम् आलवालाम्बुपायिनाम् आलवालाम्बुपायिनाम् आलवालाम्बुपायिनाम्। अस्तु। सामान्यार्थः किं मया उक्तमिति, पक्षिणः पानीयं जलं पिबतु इति धिया, धिया इत्युक्ते धीः, बुद्धिः, अंडर्स्टैंडिंग। यत्र मुनिकन्यकाः लघूनां वृक्षकानां मूले सेचनं कृतवत्यः, जलसेचनं कृतवत्यः, पुनः निर्भीकाः सन्तः पिबन्तु पक्षिणः इति कृत्वा सेचनात् अनन्तरं तत्क्षण एव गतवत्यः। तस्मिन् तम् आश्रमं राजा दिलीपः प्राप्तवान्। एतस्मिन् आश्रमे एतानि भवन्ति, एतानि दृश्यानि भवन्ति। तादृशम् आश्रमं दिलीपः सपत्नीकः प्राप्तवान् इति आश्रमस्य विशेषणम् अस्ति अत्र। निर्भीका इत्यर्थे निर्भय होके। हाँ। आम्। अत्र पश्यतु, अस्मिन् श्लोके अपि आश्रमदृश्यं च एव वर्ण्यते। आश्रमस्थाः कुमार्यः लघुवृक्षान् जलेन सिञ्चति। आवापप्रदेशेषु यत् जलम् अवशिष्टं भवति तत् पातुं पक्षिणः विश्रम्भतया आगच्छेयुः इति मत्वा ताः कन्याः जलसेचनानन्तरं तत् झटिति निर्गच्छति। आवापप्रदेशेषु આપણે ગુજરાતીમાં ક્યારી કહીએ ને, ક્યારી એ यथा वृक्षः सन्ति तस्मिन् परितः लघु गर्तः कृतमस्ति, तस्मात् तस्मिन्नेव जलं तिष्ठति। किञ्चित् यदा वयं जलं तस्मिन् स्थापयामः तत्र एव किञ्चित् जलम् अवशिष्यते। तत् जलं पातुं पक्षिणः आगच्छन्ति, परन्तु यदा वयम् इतस्ततः चलामः इति तेन सर्वे भीताः भवेयुः इति मत्वा ते जलं दत्वा तत्क्षण एव तस्मात् गच्छति एव, दूरं गच्छति इति त्यक्तवती। अस्तु। तादृशः लघुवृक्षः यत्र आसन् तम् आश्रमं दिलीपः प्रापत् इति अर्थः, भावार्थः। एतावत् पर्यन्तं किमपि सन्देहः अस्ति वा? अत्र पश्यन्तु, सेकान्ते मुनिकन्याभिस्तक्षणोज्झितवक्षकं विश्वासाय विहङ्गानामालवालाम्बुपायिनाम्। वयं पदपदार्थं पश्यामः, परन्तु सामान्य अर्थः यथा मया कथितं तदेव अस्ति। सामान्यरूपेण वयम् इति ज्ञातुं शक्नुमः। अस्तु। आङ्ग्लभाषायां धीः, बुद्धि, अंडरस्टैंडिंग। Understood. They know that the birds will be very afraid when we will be there, so that after putting the water they immediately go away from that particular place. Wherein the saplings were quitted by the hermit's daughters immediately after the watering was over,
in order to inspire confidence in the birds accustomed to drink water from the basins around the roots of the tree. अस्तु, इदानीम् अन्वयार्थ पदपदार्थं वयं पश्यामः। सेकान्ते, वृक्षमूले सेचनावसाने, सेचनं सिंचनं कुर्मः, यथा तस्य समाप्तिः भवति तस्मिन् काले सेकान्ते इति अर्थः। मुनिकन्याभिः आश्रमकुमारीभिः ऋषीणां सुताभिः आलवालाम्बुपायिनाम् आवाप प्रदेशेषु यत् सलिलम् आवपन्ति, यथा उक्तं, यथा परितः वृक्षकस्य परितः लघुगर्तः गाढगर्तः अस्ति, small pit around the small plants, just to store the water, otherwise the water will run away or the water will be drained away. So when it is like that, the birds are coming to drink water from that. So as soon as the irrigation or what the Jala Sinchanam is over, the Munikanya just get away from the particular tree and just go to another tree or to some another place, so that the birds can drink the water without any fear. तादृशं यस्मिन् आश्रमे एतादृशं चित्रमस्ति तादृशम् आश्रमं दिलीपः प्रापत् इति कविः वदति। विहंगानां पक्षिणां विश्वासाय विश्रम्भाय श्रद्धायै विश्वासं जनयितुं तक्षरोज्झितवृक्षकम् यस्मिन् क्षेत्रे लघुवृक्षः तत्क्षणे एव त्यक्ताः कुञ्जितः त्यक्तः इत्युक्ते कुञ्जति त्यक्तवती त्यजति इति अर्थः। यस्मिन् क्षेत्रे लघुवृक्षः तत्क्षणे एव त्यक्ताः भवन्ति तत्क्षेत्रम् आश्रमं प्रापत् इति अस्माभिः अध्याहृतम्। अवगच्छति वा सर्वे? सन्देहः अस्ति चेत् कृपया पृच्छन्तु, अन्यथा अहम् अग्रे गच्छामि। उज्झित त्यक्तः लेफ्ट। अच्छा, तस्मात् स्थानात् अन्यस्मात् गच्छति। तत्र वाक्यविश्लेषणं तथा विभक्ति वयं पश्यामः। क्रियापदम् अस्माभिः अध्याह्रियते प्रापत् इति। प्रथमा विभक्तौ सः इति अपि अस्माभिः अध्याह्रियते। द्वितीया आश्रमम् एतदपि अस्माभिः अध्याहृतं। तक्षणोज्झितवृक्षकम् इति आश्रमस्य विशेषणमस्ति। तृतीया विभक्ति मुनिकन्याभिः, चतुर्थी विश्वासाय, षष्ठी विहंगानाम् आलवालाम्बुपायिनाम् इति विहंगानां विशेषणमस्ति। सप्तमी सेकान्ते। अस्तु, एतस्य उपरि वयं अन्वयस्य रचनां कर्तुं शक्नुमः। अत्र चित्रमस्ति, कृपया यः कोऽपि कर्तुम् इच्छति कृपया कुर्वन्तु। आकांक्षक्रमः कथं भवति इति स्वीकृत्य वक्तव्यम्। दीपक महोदय, भवान् चिकीर्षति किम्? अस्तु, प्रापत् सः प्रापत् आलवाल अम्बुपायिनां विहंगानां विश्वासाय। न आकांक्षा कथं भवेत् इति तो मया क्रमं लिखितम् अस्ति, परन्तु आकांक्षा क्रमं कथं भवेत्? प्रश्नः कः प्रापत्? सः प्रापत्। कीदृशं कुत्र प्रापत्?
आलवाल अंबु कुत्र प्रापत्? आश्रमं प्रापत्। किं किम् आश्रमं किं प्रापत्। कर्मपदम्। अस्तु अस्तु आश्रमं प्रापत् कीदृशः आश्रमम् आलवाल पायिनाम् आश्रमं न न न न पश्यन्तु, आलवालाम्बुपायिनाम् इति विहङ्गानाम् इति पदस्य विशेषणम् अस्ति। आमाम् आश्रमस्य विशेषणानि तक्षणोज्झितवृक्षकम् इति अस्ति। अस्तु कीदृशम् आश्रमं? तक्षण उज्झितवृक्षकं, तादृशम् आश्रमं प्राप्तवान्। कैः अथवा काभिः उज्झितं? मुनिकन्याभिः। कुत्र अथवा कदा उज्झितं? सेकान्ते। इदानीं विश्वासाय अपि अस्ति। कस्य विश्वासाय? विहङ्गानां। कीदृशानां विहङ्गानाम्? आलवालाम्बुपायिनां विहङ्गानाम्। अस्तु, अत्र पश्यन्तु। प्रापत् इति अस्माभिः अद्य ह्रियते। कम् अथवा कुत्र प्रापत् आश्रमं प्रापत्? कदा प्रापत्? सेकान्ते। कीदृशम् आश्रमं? तक्षणोज्झितवृक्षकम्। काभिः तक्षणमेव उज्झितं? मुनिकन्याभिः। किमर्थम् उज्झितं? विश्वासाय। केषां विश्वासाय? विहङ्गानां। कीदृशानां विहङ्गानाम्? आलवालाम्बुपायिनां विहङ्गानां विश्वासाय मुनिकन्याभिः तक्षणोज्झितवृक्षकं सेकान्ते आश्रमं प्रापत्। अन्वयः अत्र लिखितमस्ति। रीता भगिनी, किमर्थं मौनधारितं धृतमस्ति? अन्वयः पठतु कृपया। अहं म्यूट् आसीत्। इदानीम् अन्म्यूट् अस्ति, आसम्। वदतु। अन्वयः सः आलवालाम्बुपायिनां विहङ्गानां विश्वासाय मुनिकन्याभिः सेकान्ते तत्क्षणोज्झितवृक्षकम् आश्रमं प्रापत्। अवगन्तुं शक्नुवन्ति वा सर्वे? न। कः सन्देहः अस्ति अत्र? लीना भगिनी वदतु, पृच्छतु। लीना भगिनी, प्रश्नः अस्ति वा? न श्रूयते। अस्तु, अग्रे वयं सरामः। व्याकरणंशाः तथा समासश्च। लीना भगिनी, प्रश्नः अस्ति खलु? Do you have any questions? दीपक महोदय, अहं भवन्तं को-होस्ट् कृतवान् आसम्। कृपया सर्वान् म्यूट् कुर्वन्तु। सेकान्ते, सेकस्य अन्तं, तस्मिन् षष्ठी तत्पुरुष समास। सेक इत्युक्ते किम्? सिच् इति कश्चित् धातुः, तस्मात् घञ् इति प्रत्ययः भवति। अकारान्त पुल्लिंग सप्तमी एकवचनम्। सिच् धातोः घञ् प्रत्ययः। कृदन्त रूपम् अस्ति सेकान्ते, सेक अधिकम् अन्ते। मुनिकन्याभिः, मुनिनां कन्याः, ताभिः षष्ठी तत्पुरुषः समासः। आकारान्त स्त्रीलिंग तृतीया विभक्ति बहुवचनम्। एक निमिषम्, एक निमिषम्। आलवालाम्बुपायिनाम्। आलवालाम्बु, आलवालस्य अम्बु, अम्बु इत्युक्ते जलम्। षष्ठी तत्पुरुष समासः। पायिनः, पातुं शीलं येषां ते।
तद्धितान्त शब्द मतु मतु प्रत्यांत नीनी प्रत्ययः भवति अत्र पा धातु नीनी प्रत्ययः पायिनः पातुं शीलं येषां ते तद्धितान्त शब्दः आलवालाम्बुपायिनाम् आलवालाम्बुपायिनः तेषां षष्ठी तत्पुरुषः समासः नकारान्त पुल्लिंग षष्ठी बहुवचनम् तत्क्षणोज्झित वृक्षकम् सः क्षणः तत्क्षणः तत्क्षणोज्झिताः तत्क्षणे उज्झिताः तत्क्षणोज्झित वृक्षकम् तत्क्षणोज्झिताः वृक्षकाः यस्मिन् आश्रमे सः दिस इज अ बहुव्रीहि समासः तत्क्षणोज्झिताः वृक्षकाः यस्मिन् आश्रमे सः आश्रमं तम् इति प्राप्तवान् तत्क्षणोज्झित वृक्षकः इति प्रातिपदिकं भवति तम् बहुव्रीहि समासः अकारान्त तत्क्षणोज्झित वृक्षक शब्दः द्वितीया विभक्ति एकवचनम् विहंगानाम् अकारान्त पुल्लिंग षष्ठी बहुवचनम् विश्वासाय अकारान्त पुल्लिंग चतुर्थी एकवचनम् कृदन्त उज्झितः उञ्झ उञ्झ उत्सर्गे इति धातुः कृत प्रत्ययः त्यक्तः इति अर्थः लेफ्ट और गो अवे फ्रॉम समथिंग अकारान्त पुल्लिंग प्रथमा विभक्ति एक वचनम त्रिषु लिंगेषु अपि भवति उज्जितः उज्जिता उज्जितम् तद्धित शब्दाः वृक्षकाः लघुवृक्षाः ह्रस्वार्थे कप् इति कश्चित् प्रत्ययः अस्ति लघु यथा बालकः लघु बालः अस्ति लघु बालकः बालः अस्ति चेत् बालकः इति वृक्षः अस्ति लघु वृक्षः अस्ति चेत् वृक्षकः इति लघु अर्थे कप् प्रत्ययः वृक्ष अधिकं कप् वृक्षकः पायि इत्युक्ते यस्मिन् पातुं शीलमस्ति पायिनः प्रथमा विभक्तौ पायि इति भवति पा प्लस णिनि प्रत्ययान्त शब्दः अस्तु अस्मिन् श्लोके कोऽपि सन्देहः अस्ति चेत् कृपया पृच्छतु श्लोकस्य पारायणं कुर्मः यदा मनसि कोऽपि प्रश्नः उदेति चेत् प्रष्टव्यः If you have any doubt in the shloka, please do ask. सेकान्ते मुनिकन्याभिस्तक्षणोज्झितवृक्षकम् विश्वासाय विहङ्गानाम् आलवालाम्बुपायिनाम् श्रीलका भगिनी कृपया वक्तुमिच्छति वा वदतु आं महोदय सेकान्ते मुनिकन्याभिस्तत्क्षणोज्झितवृक्षकम् विश्वासाय विहङ्गानामालवालाम्बुपायिनाम् उत्तमम् सुनंदा भगिनी भवती वक्तुमिच्छति आं महोदय नमस्कार नमस्कार सेकान्ते मुनिकन्याभिस्तत्क्षणोचित् वृक्षकम् विश्वासाय विहङ्गानाम् आलवालाम्बुपायिनाम् तत् तत् क्षणोज्झित वृक्षकम् तत् पुनः एकवारं वदतु तत् क्षणोचित् वृक्षकम् झित् नास्ति झित तस्य हलन्त नास्ति खलु तत् क्षणोज्झित झित् न झित तत् क्षणोचित् वृक्षकम् एकं वार पुनः एकवारं पठतु सेकान्ते मुनिकन्याभिस्तत्क्षणोज्झितवृक्षकम् विश्वासाय विहङ्गानाम् आलवालाम्बुपायिनाम् उत्तमम् दक्षा भगिनी वक्तुमिच्छति वा
वक्तुम् महोदय इच्छति वा? अहं प्रयत्नं अहमिच्छामि। शङ्कर महोदय भवान् वदतु। सेकान्ते निमिषम् मुनिकन्याभिस्तक्षणोञ्जितवृक्षकम् विश्वासाय विहङ्गानामालवालाम्बुपायिनाम्। उत्तमम्। दक्षा भगिनी वक्तुम् इच्छति वा? एकान्ते मुनिकन्याभिस्तक्षणोचितवृक्षकं विश्वासाय विहङ्गानाम् विष्णुमनाम् आलवालाम्बुपायिनाम्। यदा वयं यतिः कुर्मः तथा विश्वासाय विहङ्गानाम् इति वदामः। यदा यति न कुर्मः विश्वासाय विहङ्गानाम् आलवालाम्बुपायिनाम्। We split only when we are pausing. We are taking a pause. So every time when we are taking a pause, we should not say that Vishwasaya Vihanganam. Only when we are stopping, we want to stop. So when I'm teaching, I need to stop because I have to make you understand the shloka. But when I'm doing a parayanam, it is not necessary that I should stop at the sandhi or the yati. Otherwise, there is no meaning of the shloka. Sekante munikanyabhistachanojdhita vrikshakam. Anantaram anyat katham bhavet. Sekante munikanyabhihi tachanojdhita vrikshakam. Tatra kanyabhi asti. Tachanojdhita vrikshakam. परंतु पारायणं कुर्वते सति कन्या मुनिकन्याभिस्तच्छणोजितवृक्षकम्। विश्वासाय विहङ्गानामालवालाम्बुपायिनाम्। विश्वासाय विहङ्गानाम् आलवालाम्बुपायिनाम्। See the difference? विश्वासाय विहङ्गानाम् आलवालाम्बुपायिनाम्. We stop at Vishwasaya Vihangana Malavalambupainam when you are doing a parayanam. Vishwasaya Vihangana Malavalambupainam. And when we are doing a stop or yati, Vishwasaya Vihanganam Alavalambupainam. Okay? Hope everyone understands. आं महोदय, इदानीम् अवगतम्। 25तमः श्लोकः वयं स्वीकुर्मः। एकनिमिषम्। इदानीं ऋषिकुमाराः अस्माभिः दृष्टाः, ऋषिकन्याः अपि अस्माभिः दृष्टाः किं कुर्वन्ति इति। इदानीं ये मृगाः अस्माभिः पूर्वं दृष्टाः, ये पटुजद्वाराणि अवरुद्ध्य तिष्ठन्ति, इदानीं तैः निवारधान्यानि प्राप्तानि। वयं सामान्यरूपेण किं पश्यामः, यथा गौः अथवा तादृशां ये पशवः सन्ति, आदौ यथा चरन्ति झटिति झटिति निगिलति. They just gulp down when they are grazing, and after some time, when they find the time, they just sit down and they again chewing the gut, take out from the gut, and again they start chewing and chewing again and again. Charvita charvanam kurvanti. How do you say it in English? Either chewing the cud is the right word, and charvita charvanam is the proper word in Sanskrit. Yat dhanyam charvitam adau punha charvitam adya punah galbhagat punah dantbhage nitya aniya punah tasya charvanam करणीयम्। આપણે ગુજરાતીમાં વાગોળવું કહેવાય ને, સોરી, આઈ એમ
because some of my friends here are Gujarati, so I try and do some in between words in Gujarati so that it is clear to them. अस्तु, जुगाली करना हिंदी में भी बोलते हैं हम लोग. Hope you understand what I am trying to explain. If not, that particular what they are doing, there is a word in the Sanskritam is romantham. Romantham is chewing the cud again and again, which has already been grazed before. Okay? So सायंकाले यदा दिलीपः सायंकाले आश्रमं प्रापत्, अतः आतप अपगमे यथा आतपः अपगच्छति तस्मिन् समये वातावरणः किञ्चित् शीतलम् अस्ति. तस्मिन् समये यथा आश्रमपुटजस्य प्राङ्गणे ये मृगाः उपविश्य निवारधान्यं पुनः पुनः चर्वणं करोति, रोमन्थनं करोति इति कविः वक्तुमिच्छति. आश्रमे एतादृशं दृश्यं दिलीपेन दृष्टः. आतपत्यय संक्षिप्त निवारासु निषादिभिः मृगैर्वर्तित रोमन्थ मुटजाङ्गन भूमिषु. आतपात्यय संक्षिप्त निवारासु निषादिभिः मृगैर्वर्तित रोमन्थ मुटजाङ्गन भूमिषु. पुनः एकवारम्. आतपात्यय संक्षिप्त निवारासु निषादिभिः मृगैर्वर्तित रोमन्थं उटजाङ्गन भूमिषु. अवगन्तुं शक्यते वा? आतपात्यय संक्षिप्त निवारासु निषादिभिः मृगैः वर्तित रोमन्थं उटजाङ्गनं भूमिषु. अत्र मृगाः उपविश्य तस्य चर्वितधान्यं पुनः पुनः चर्वणं करोति एव अस्मिन् श्लोके लिखितमस्ति. कीदृशम् आश्रमे दृश्यमस्ति इति पुनः कविः वदति. अस्तु, स्थिति सामान्य अर्थः इति वयं पश्यामः. पदच्छेदः वयं कुर्मः. आतपात्य सम्पूर्णपदमस्ति. आतपात्य संक्षिप्त निवारासु इति समस्तपदमस्ति. वयं पदविवरणं द्रक्ष्यामः. निषादिभिः मृगैः वर्तित रोमन्थं उटजाङ्गन भूमिषु. उटज आङ्गन भूमिषु. उटज इत्युक्ते पर्णकुटीरं, पर्णशाला, पर्णकुटीरम् अस्ति. तस्यां प्राङ्गणे ऋषिमातरः धान्यानि शोषणाय विस्तारितं कृतमस्ति. यदा सायंकाल आगच्छति वातावरणं किञ्चित् शीतली भवति. अनेन तस्य ये धान्यं विस्तारितम् इति एकत्रीकरोति. तत्र राशिकृतिं करोति इति लिखितमस्ति. यस्मिन् आश्रमे प्राङ्गणे एतादृशः राशिकृतानि धान्यानि आसन्, तस्मिन् प्राङ्गणेषु मृगाः अपि उपविश्य चर्वणं कुर्वन्तः सन्तः तादृशम् आश्रमं दिलीपः सपत्नीकः प्रापत् इति वदति कविः. आश्रमस्य वर्णनम् एव जायते इति अत्र. आतपात्यय संक्षिप्त निवारासु निषादिभिः मृगैः वर्तित रोमन्थं उटजाङ्गन भूमिषु. कोऽपि वक्तुमिच्छति वा? अनुवक्तुमिच्छति वा? आम् महोदय. आतपात्यय संक्षिप्त निवारासु निषादिभिः मृगैर्वर्तित रोमन्थ मुटजाङ्गन भूमिषु.
आतपात्यय संक्षिप्ता निवारासु निषादिभिः मृगैर्वर्तितरोमान्तं मुक्तजाङ्गन भूमिषु। उत्तमम्। श्रीलेखा भगिनी। आतपात्यय संक्षिप्त निवारासु निषादिभिः मृगैर्वर्तितरो मन्थ मुटजाङ्गन भूमिषु। उत्तमम्। अहं श्रीलेखा वदामि? भगिनी। एक आम्, निमिषं। श्रीलेखा भगिनी। आतपात्यय संक्षिप्त निवारासु निषादिभिः मृगैर्वर्तितरो मन्थ मुटजाङ्गन भूमिषु। उत्तमम्। दीपक महोदय। आतपात्यय संक्षिप्तानि वारासु निषादिभिः मृगैर्वर्तित रोमन्थम् उटजाङ्गन भूमिषु। अत्र पश्यतु, अत्र अनुष्टुप् छन्दे छन्दबद्धः अयं श्लोकः। अत्र वयं किं कर्तुं शक्नुमः? अष्ट वर्णानि सन्ति खलु। एवं तां स्वीकृत्य वयं आतपात्यय संक्षिप्त निवारासु निषादिभिः मृगैर्वर्तित रोमन्थम् उटजाङ्गन भूमिषु। उत्तमम्। मृगैर्वर्तितरो मन्थ मुटजाङ्गन भूमिषु। अस्तु। सगुणाबेन यदि अस्ति चेत् कृपया वदतु। सुन्दरेश महोदय, भवान् विवक्षति वा? आतपात्यय संक्षिप्त निवारासु निषादिभिः मृगैर्वर्तिररो मन्द मुडजाङ्गन भूमिषु। ऊटजाङ्गन भूमिषु। मृगैर्वर्तितरो मन्द मुडजाङ्गन भूमिषु। मृगैर्वर्तितरो मन्थ मुटजाङ्गन भूमिषु। शनैः शनैः वयं वदामः। शनैः शनैः वदामः। आम् महोदय, अहं वदामि। अस्तु। सगुणाबेन वक्तुम् इच्छति वा? वदतु। आतपात्ये संक्षिप्त निवारासु निषादिभिः मृगैर्वर्तितरो मन्थं मुटजाङ्गन भूमिषु। पुनः एकवारम्। आतपात्य संक्षिप्त निवारासु। आतपात्यय संक्षिप्त। आतपात्यय संक्षिप्त। आम् महोदय। आतपात्यय संक्षिप्त निवारासु निषादिभिः मृगैर्वर्तित। निषादिभिः विसर्गस्य उच्चारणं कुर्यात्। आतपात्ये संक्षिप्त निवारासु निषादिभिः मृगैर्वर्तितरो मन्थ मुटजाङ्गन भूमिषु। उटजाङ्गन भूमिषु। उत्तमम्। उत्तमः प्रयत्नः। सर्वैः उक्तः इति मन्ये। तर्हि पदच्छेदः कुर्मः। दक्षा भगिनी वक्तुम् इच्छति वा? आतपात्यय संक्षिप्त निवारासु। एक निमिषं। आतपात्यय एक निमिषं, मेसेज आगच्छति तर्हि समस्या अस्ति। आतपात्यय संक्षिप्त निवारासु निषादिभिः मृगैर्वर्तितरो रोमन्थ मुटजाङ्गन भूमिषु। उटजाङ्गन भूमिषु। उत्तमम्। अग्रे सरामः। पदच्छेदः पश्यामः। आतपात्यय संक्षिप्त निवारासु। संक्षिप्त समस्तपदं। निषादिभिः मृगैः वर्तितरोमन्थम् उटजाङ्गन भूमिषु।
एतानि पदानि सन्ति। अत्र एतस्मिन् एतेषु पदेषु सन्धयः का मृगैः अधिकं वर्तित विसर्गस्य रेफादेशः मृगैर्वर्तित अत्र मृगैर्वर्तित रेफादेशः आतपात्यय आतप अत्यय सवर्ण दीर्घ संधि आतपात्यय आतप अधिकम अत्यय आतपात्यय सवर्ण दीर्घ संधि उटज अधिकम अंगन उटजांगन सवर्ण दीर्घ संधि। अवगम्यते वा? आं महोदय। सामान्यार्थ वयं पश्यामः। यत्र आश्रमे सायंकाले पर्णशालानां चत्वरप्रदेशेषु प्रांगणे कोर्ट्यार्ड आंग्लभाषायां वदामः तृणधान्यानि राशीकृत्य स्थापितानि आसन्। तत्र उपविश्य आश्रमस्य मृगाः चर्वितचर्वणं चूइंग द च्यूड ऑलरेडी च्यूड कुर्वन्ति स्म। एतादृशं वसिष्ठस्य आश्रमं राजा दिलीपः प्राप्तवान्। So this is just the explanation of the ashramam with different visheshana. कीदृशम् आश्रमं दिलीपः प्राप्तवान् एतादृशम् आश्रमं दिलीपः प्राप्तवान्। अस्मिन् श्लोके आश्रमस्य अपरं मनोहरं दृश्यं वर्ण्यते। अत्र वसिष्ठमुनेः आश्रमस्य पर्णशालायां चत्वरप्रदेशेषु तृणधान्यानि राशीकृतानि सन्ति। So the grains have been heaped together at different places. At the same time, मृगाः अपि तत्रैव तिष्ठन्ति रोमन्थति अपि रोमन्थनं कुर्वन्ति। आतपस्य अपगमे सति मृगाः तत्र रोमन्थाय सुखेन उपविष्टाः। एतत् सुन्दरं दृश्यं दम्पती अपश्यताम्। अस्तु, अवगमनाय क्लेशः नास्ति खलु? Where the deer were chewing the cud, squatting in the courtyards of the huts in which wild rice had been collected into heaps at the decline of the evening sunshine. तो संध्याकाले सायंकाले एव दिलीपः आश्रमं प्राप्तवान्। तस्मिन् समये यत् चित्रम् अस्ति तत् चित्रम् एव कविः वर्णयति। वाक्य विश्लेषणं विभक्तिं पश्यामः। क्रियापदम् अस्माभिः अध्याह्रियते प्रापत् इति। विभक्तिः प्रथमा विभक्तौ सः इति अपि अध्याह्रियते। सः इत्युक्ते दिलीपः प्रापत्। द्वितीया पुत्र प्रापत् इति अपि अस्माभिः अध्याह्रियते। आश्रमं प्रापत्। वर्तित रोमन्थम् इति आश्रमस्य विशेषणं। रोमन्थम् आश्रमं प्रापत्। तृतीया विभक्तौ मृगैः निषादिभिः। सप्तमी विभक्तौ उटजांगन भूमिषु आतपात्यय संक्षिप्त निवारासु। वयं पदस्य विवरणं पश्यामः। अनन्तरं अस्मिन् स्थाने केवलं पदविवरणम् एव पश्यामः। तस्य का विभक्ति, क्रियापदं किम्। यथा वयम् एतादृशं विश्लेषणं कुर्मः तदा अन्वय कर्तुं किञ्चित् सुलभतरः भवति। तत्र पदपदार्थं पश्यामः। आतपात्यय संक्षिप्त निवारासु। आतपस्य अपगमे, passing away of the heat of the sun, आतप of the heat। यासु भूमिषु तृणधान्यानि राशीकृतानि। So in that place in which the grains were stocked in the heap at the time of the sunset, as we can say. Sankshipta iti
सम इति उपसर्गेण सह क्षिप इति धातोः क्तप् प्रत्ययः हिप् टुगेदर इति अर्थः। उटजांगन भूमिषु पर्णशालानाम् अजिरस्य भूमिषु प्रांगणेषु पर्णशालानां बहिर्भागेषु निषादिभिः उपविष्टैः मृगैः हरिणैः वर्तित रोमन्थम् यस्मिन् आश्रमे हरिणैः अटनावसरे चर्वितानां निवारधान्यानाम् उपविश्य पुनश्चर्वणं क्रियते तम् इति आश्रमस्य विशेषणम्। वर्तित रोमन्थम्, रोमन्थम् इत्युक्ते पुनः पुनः चर्वणं कुर्वन्ति ते इति रोमन्थम् इति कथ्यते। परन्तु कुत्र इत्युक्ते यस्मिन् आश्रमे आंगणे प्रांगणे उटजानां प्रांगणे ते मृगाः उपविश्य पुनः पुनः चर्वणं कुर्वन्ति तादृशम् आश्रमं दिलीपः सपत्नीकः प्राप्तवान् इति कविः वदति। आश्रमं प्रापत् इति अध्याह्रियते अस्माभिः। आकांक्षाक्रमः वयं पश्यामः। अत्र पश्यतु, प्रापत् इति क्रियापदं। कः प्रापत्? सः दिलीपः अस्माभिः अध्याह्रियते। कुत्र प्रापत् अथवा किं आश्रमं प्रापत्? कीदृशम् आश्रमं? वर्तित रोमन्थम् आश्रमं प्रापत्। कैः वर्तित रोमन्थं? मृगैः वर्तित रोमन्थम्। कीदृशैः मृगैः? निषादिभिः मृगैः वर्तित रोमन्थम् आश्रमं सः प्रापत्। पुनः कुत्र प्रापत्? तत्र विशेषणम् उटजांगन भूमिषु। पुनः तस्य विशेषणम् आतप अत्यय संक्षिप्त निवारासु। कीदृशेषु भूमिषु? भूमिः इति शब्दस्य विशेषणं पुनः आतपात्य संक्षिप्त निवारासु इति विशेषणम् अस्ति। तत्र आकांक्षाक्रमः पश्यतु। कम् अथवा कुत्र प्रापत्? आश्रमं। कः प्रापत्? दिलीपः। कीदृशम् आश्रमं? वर्तित रोमन्थम्। कैः वर्तित रोमन्थं? मृगैः। कीदृशैः मृगैः? निषादिभिः उपविष्टैः मृगैः। कुत्र निषादिभिः? उटजांगन भूमिषु। सीटेड वेयर? उटजांगन प्रांगणे। कीदृशेषु उटजांगन भूमिषु? आतपात्यय संक्षिप्त निवारासु। तादृशीषु भूमिषु उटजांगन भूमिषु निषादिभिः मृगैः वर्तित रोमन्थम् आश्रमं सः दिलीपः प्रापत् इति। अवगन्तुं शक्यते वा कष्टं क्लिष्टः भवति? So when we are doing Vakya Vishleshanam and Vibhakti, what we are basically doing is segregating the different padani together, right? So we are keeping all the Prathama Vibhakti Pradani together, Dvitiya Vibhakti together. We are identifying the different Vibhakti for what? To use in the Anvayaha. So just you see, Saha, when we are using the Prathama Vibhakti, generally it denotes the Karta. So Saha Prapat. If there is any Visheshana, that will always be in a Prathama Vibhakti, because Visheshana is always be the same Vibhakti, Vachanam and Linga as per the Visheshya. We have already studied that. So if it is in a Prathama Vibhakti or Dvitiya Vibhakti or Dvitiya, and whatever Vibhakti will be there, Visheshana will always follow the Ling, Vibhakti and Vachanam of the Visheshya. So atra pashyatu ashramam iti dvitiya vibhaktau asti. Tasya visheshanam api vartita romantham iti dvitiya vibhaktau asti. Atra mrugaihi atra tritiya vibhakti bahuvachanam. Tasya visheshanam nishadibihi tritiya bahuvachanam. So yad lingam yad vachanam yacha vibhakti visheshasya tal lingam tad vachanam sacha vibhakti visheshanasyapi. This
karika has to be kept in mind always. अतः अन्वयः कथं भवेत्? आतपात्यय संक्षिप्त निवारासु कुटजांगन भूमिषु निषादिभिः मृगैः वर्तित रोमन्थम् आश्रमं पापत् दिलीपः प्रापत् सः प्रापत्। अस्तु, इदानीं व्याकरणंशाः समासः। आतपात्यय संक्षिप्त निवारासु. So when we are saying that this type of bigger words, we initially gets very afraid what it can be. This is a samasta padam. We understand samasa asti atra. So gradually we break into two in the set of two. Samasa always happens between two padas, not all together. So first we take atapatyaya. So what is atapatyaya? Atapasya atyayah. Atyayah apagamaha. Gacchati. So atapasya, when it is a shashti vibhakti, so first will be shashti tatpurusha samasa. ये जनाः कोविद पाठ्यक्रमे पठितवन्तः ये कदाचित् जानीयुः अस्माभिः समासः तत्र पठिताः। षष्ठी तत्पुरुष आतपस्य अन्ते इति अर्थः। इदानीं वयम् आतपत्यः इति एतेन अनेन पदेन सह पुनः एक अन्य पदं योजयामः। आतपात्यय संक्षिप्त निवारासु. So संक्षिप्त निवारासु is a second padam. We can again break down to that padam also. आतपात्यये संक्षिप्ताः निवाराः यासु ताः. This is a bahuri samasa. It does not indicate the nivara or bhumi. It indicates the ashrama which contains that bhumi. So it indicates the third thing, third person. It is it's very easy to identify bahurihi samasa. So like pitambaram, pitam ambaram, yellow cloth. So it is a two type of samasa. Say when it's a pitam ambaram, ambaram is the vastra. So it is an adjective of pitam is an adjective of ambaram. So visheshana purvapada karma dharaya samasa. But we want to say that the person who is wearing the pitambaram, then the vibhakti will change. Pitambaraha, it will happen. It will not be pitambaram, it will be pitambaraha. Astu, pitam ambaram yasya saha, pitambaraha. So this is the minute thing we have to keep in mind. Sandarbha drashtavyaha sarvada. Utajangana bhumishu. Utajangana, take two padam together. Utajanam angana bhumayaha. Tasu, shashti tatpurusha. Utajanam anganaha, utajangana, utajanam utajangana bhumayaha. Tasu, shashti tatpurusha samasa. Ikaranta strilinga saptami bahuvachanam. Vartita romantham. Vartitah romantha yasmin saha. Vartita romantha tam. So where that punah punah charvanam bhavati, that ashramam. We are not identifying the mrugaha here. Where that particular chewing is happening repeatedly, that ashramam we are talking about. So again, it is a bahuvrihi samasa. Akaranta pullinga dvitiya vibhaktau ekvachanam. Mrugaihi sarve jananti akaranta pullinga tritiya vibhakti bahuvachanam. Saha dakaranta tad sarvanam shabdaha pullinga prathama ekvachanam. Ashramam. Ashramam iti pullinga api bhavati napunsaklinga api bhavati. Tari atra vayam pullinga iti padam svikrutam svikurmaha. Akaranta pullinga dvitiya vibhaktau ekvachanam. Prapat
प्र इति उपसर्गेण सह आप इति धातोः कर्तरि लुङ्लकार प्रथम पुरुष एकवचनं परस्मैपदी धातुः इति रूपम् आप्लो इति धातुः भवति। अत्र अस्मिन् श्लोके कृदन्तानि अपि सन्ति संक्षिप्ताः। सम् इति उपसर्गेण सक्षिप् इति प्रेरणे धातोः कप् क्तप् प्रत्ययः लट्लकारे क्षिपति इति भवति। संक्षिप्त क्षिपति इति आकारान्त स्त्रीलिंग प्रथमा बहुवचन। अस्मिन् श्लोके संक्षिप्ताः निवाराः निवार भूमि इति स्त्रीलिंग शब्द अस्ति। संक्षिप्ताः इति वर्तितः वृत वर्तने इति धातोः कृतप् प्रत्ययः। वयं आत्मनेपदी धातु अस्ति वर्तते इति वयं वदामः खलु। वर्तते वर्तेते वर्तन्ते लट् लकारे भवति। तत्र क्त प्रत्यये जाते सति वर्तित इति पदं भवति। अकारान्त पुल्लिंग प्रथमा एकवचनम्। तद्धितान्त शब्दाः निषादिभिः निषिदन्ति षिद् शद्रो इति धातोः नि उपसर्गेण सह तत्र निषीदति इति भवति। यदा लट्लकारे भवति चेत् निषीदन्ति इति उपविशन्ति। निषीदन्तुं तच्छिलाः शीलं येषां ते निषादिन् इति प्रातिपदिकम्। निषादिन् णिनि प्रत्यय नि उपसर्ग षद् धातोः णिनि प्रत्यय निषादिन् इति प्रातिपदिकं भवति। तत्र निषादी निषादिनौ निषादिनः इति प्रथमा विभक्तौ निषादिभिः तृतीया विभक्तौ बहुवचनम्। निषादिन् शब्दः इति तद्धितान्त शब्दः णिनिमतु प्रत्ययः। आतपः आसमन्तात् तापयति संतापं जनयति इति आतपः। We know the heat. यावत् पर्यन्तं वर्तते तावत् पर्यन्तं तापयति। So it is heating till the time it happens. Till the time it is heating, it exists. So akaranta pullinga prathama vibhakto ekvachanam. आंग इति उपसर्गेण सह तप इति धातोः अच् इति कश्चित् प्रत्ययः। So you are not supposed to know all these details, but if you are interested, then I am telling you how this vyutpatti of the shabda, how it comes. We gradually, generally we know, we come across many similar words, but we don't know how these words are made of. Because in Sanskritam, each and every word, 99% words are coming from a dhatu and a pratyaya. Some or nam padani, many of them, but many of the nam padani are also extracted from a dhatu and a pratyaya, like krudantaha shanti. Krudantaha bhavanti dhatuh prat pratyayaha tari krudantaha bhavanti. Tari yada nama इति पदं भवति तेन सह यदा वयं तद्धित प्रत्यय योजयामः पुनः एक नाम पदं भवति। तेन सह यदा वयं स्त्री प्रत्ययः योजयामः तर्हि तस्य स्त्रीत्वं द्योतयितुं वयं स्त्री प्रत्यय योजयामः। अस्मिन् श्लोके सन्देहः अस्ति खलु? वा समापयामः वा एकं श्लोकं कर्तुम् इच्छति? वदतु। एकं श्लोकं कर्तुम् इच्छामि। कुर्वन्ति कर्तुम् इच्छन्ति चेत् अस्तु। इदानीं मृगाः तत्र स्थिताः उपविश्य चरवन्ति। महोदय वदतु। ऊटज इत्युक्ते आश्रमं महोदय। न ऊटज पर्णशाला पर्णकुटीरः ऊटज। अस्तु महोदय, धन्यवादः। ऊटजस्य प्राङ्गणः ऊटजाङ्गनः। हट हट ऊटज हट हट आङ्ग्लभाषायां हट इति वदामः। अस्तु महोदय।
इदानीं यदा दिलीपः आश्रमस्य समीपे आगच्छति, आश्रमे न प्रविशति इदानीमेव, सः कुत्रचित् धूमः आगच्छति, धूमः स्मोक्, सः धूमः यज्ञस्य धूमः इति प्रतिभाति। धूमः विशिष्ट सुगन्धैः युक्तः अस्ति। यत्र यदा वयं यज्ञः कुर्मः, यागादि कुर्मः, तस्मिन् हविः योजयामः, वयं तस्मात् वयं आहुति सामग्र्यः वयं स्थापयामः। तेषां यदा सुगन्धिः भवति, पवनेन सह इतस्तत्र सर्वत्र प्रसरति। तत्र किं कविः वक्तुम् इच्छति, यदा सः दिलीपः सपत्नीकः आगतवान्, तस्मिन् समये यज्ञस्य धूमः अपि उद्गच्छति। तेन सह पुनः सुगन्धः अपि वर्तते, प्रसारितः भवति इति कविः वदति इति प्रतिभाति यत् सः धूमः दिलीपस्य आगमनाय एव स्वागतं कर्तुम् आगच्छति इति प्रतिभाति। कवेः कल्पना अति अस्ति, तत् धूमः अपि स्वागतं करोति, तथा च तस्य पवित्रीकरोति अपि। पुनाति इति पवित्रीकरणं, पवित्रीकरोति। यत्र आगच्छति, कोऽपि आगच्छति, तत्र यथा हवनं यागादि भवति, धूमः अपि भवति। So when there is a fire, there is a cloud, Smoke, sir. smoke also. So by seeing the smoke, the other persons can also imagine that there must be homa and yagna going on. So durat deshat anyat sthanat api अतिथयः अपि आगच्छन्ति। यथा अस्मिन् सन्दर्भे केवलं दिलीपस्य वर्णनं क्रियते, परन्तु अन्यात् अतिथयः अपि आगच्छन्ति। तेषां सर्वेषां पवित्रीकर्तुं, तान् सर्वान् पवित्रीकर्तुम् इति अग्नेः धूमः प्रसरति, सुगन्धयुक्तधूमः प्रसरति इति कविः वक्तुम् इच्छति अस्मिन् श्लोके। अभ्युत्थिताग्निपिशुनैः अतिथिर्नाश्रमोन्मुखान् पुनानं पवनोद्धूतैर्धूमैराहुतिगन्धिभिः। अभ्युत्थिताग्निपिशुनैः अतिथीनाश्रमोन्मुखान् पुनानं पवनोद्धूतैर्धूमैराहुतिगन्धिभिः। शनैः शनैः वदतु। अभ्युत्थिताग्निपिशुनैः अतिथीनाश्रमोन्मुखान् पुनानं पवनोद्धूतैर्धूमैराहुतिगन्धिभिः। अभ्युत्थिताग्निपिशुनैः अतिथीनाश्रमोन्मुखान् पुनानं पवनोद्धूतैः धूमैः आहुतिगन्धिभिः। अस्तु, कोऽपि वक्तुमिच्छति? अहं प्रयत्नं करोमि। हाँ, करोतु सुनन्दा भगिनी। हाँ। शनैः शनैः वदतु, शनैः शनैः हाँ। वदतु। अभ्युत्थिताग्निपिशुनेर् इति। पिशुनैः, अत्र पिशुनैः एव। पिशुनैः। अभ्युत्थिताग्निपिशुनैः। अभ्युत्थिताग्निपिशुनैः अतिथीनाश्रमोन्मुखान् अतिथीनाश्रमोन्मुखान् पुनानं पवनोद्धूतैः धूमैराहुतिगन्धिभिः। पुनः एकवारं। अभ्युत्थिताग्निपिशुनैः अभ्युत्थिताग्निभिः
अप- अग्निपिशुनैः हाँ, अभ्युत्थिताग्निपिशुनैः अभ्युत्थिताग्निपिशुनैः अतिथीनाश्रमोन्मुखान् पूनानं पवनोद्भुतैः धूमेराहुतिगन्धिभिः। उत्तमम् उत्तमम्। धन्यवादः। अन्य कोऽपि वक्तुमिच्छति? अहं वदामि महोदय। हा, श्रीलेखा भगिनी वदतु। अभ्युत्थिताग्निपिशुनैरतिथीनाश्रमोन्मुखान् पुनानं पवनोद्भूतैर्धूमैराहुतिगन्धिभिः। उत्तमम् उत्तमम्। रक्षा धन्यवाद। भगिनी? अभ्युत्थिताग्नि अग्निपिशुनैः अतिथीनाश्रमोन्मुखान् पुनानं पावना पवनो पवनो अच्छा पुनानं पवनो धूते धूमैः आहुतिगन्धिभिः आहूति नास्ति, आहुति। आहुतिगन्धिभिः दीर्घ उकार नास्ति, ह्रस्व उकार अस्ति। आहुतिगन्धिभिः भूतैर्धूमैर आहुतिगन्धिभिः। आहुतिगन्धिभिः। अस्तु, पदच्छेदः वयं पश्यामः। शंकर महोदय वदतु। अभ्युत्थिनाग्निपिशुनैः पुनः पुनः पुनः। अभ्युत्थिनाग्निपिशुनैः इति नास्ति, अभ्युत्थिताग्निपिशुनैः। अभ्युत्थिताग्निपिशुनैः अतिथीनाश्रमोन्मुखान् पुनानं पवनोद्भुतैः धूमैराहुतिगन्धिभिः। उत्तमम्। यदा शनैः शनैः वदामः चेत् श्लोकस्य उच्चारणम् अपि सम्यक् भवति। अस्तु, अस्मिन् श्लोके सन्धयः सन्ति। कः वक्तुमिच्छति? को वा वक्तुमिच्छति? अहं वदामि महोदय। हाँ, वदतु। अभ्युत्थिताग्नि पिशुनैः अभ्युत्थिताग्निपिशुनैः अधिकम् अतिथीन् आश्रमोन्मुखान्। न सन्देह नाम किम्? अस्तु, अभ्युत्थिताग्निपिशुनैः अधिकम् अतिथि, अत्र विसर्गस्य रेफादेशः। अनन्तरम् अतिथीन् आश्रमोन्मुखान् तद् संयोगं महोदय। अतिथीन् अधिकम् आश्रमोन्मुखान् संयोगं। पुनानं अनुस्वारसन्धि। पवनोद्भूतैः अधिकं धूमैः अत्र विसर्गस्य रेफः। धूमैः अधिकम् आहुति गन्धिभिः, अत्रापि विसर्गस्य रेफादेशः। उत्तमम्। अत्रापि एका सन्धिः अस्ति, अभ्युत्थिताग्नि। अभि अधिकम् उत्थिताग्नि। अत्रापि अभ्युत्थित अग्नि सवर्णदीर्घ। अभ्युत्थित अग्नि अधिकं सवर्णदीर्घ। अभ्युत्थित अधिकम् अग्निपिशुनैः सवर्णदीर्घसन्धिः। अग्निपिशुनैः अधिकम् अतिथीन् विसर्गस्य रेफादेशः। आश्रम अधिकम् उन्मुखान् गुणसन्धिः। आश्रमोन्मुखान् आश्रम उन्मुखान् इति भगिनी त्यक्तवती। आं महोदय। पवनः अधिकम् उद्धुतेः गुणसन्धि। पवनोद्धुतेः अत्रापि न उक्तवती खलु। पवन उद्धुतैः गुणसन्धिः। उद्धुतैः अधिकं धूमैः विसर्गस्य रेफादेशः। धूमैः अधिकम् आहुति विसर्गस्य रेफादेशः। अवगन्तुं शक्यते वा सन्धयः विषये? वयं सामान्यार्थं पश्यामः। यथा उक्तम्, आश्रमे मुनिजनैः कृतस्य हवनस्य गन्धेन युक्तः धूमः वायोः कारणेन इतस्ततः प्रतरति। तं धूमं दृष्ट्वा आश्रमे हवनं चलति इति मत्वा आश्रमं प्रति अतिथयः आगच्छन्ति स्म।
एतादृशम् आश्रमं राजा दिलीपः प्राप्तवान्. So we are doing the Punanam again. So Vasishthashrame Yagnakundatah Uttitah Ahuti Gandhayukta Dhumaha Pavana Prasutah San Ashrama Parisaram Pravishanto Ratharudhau Atithi Sudakshina Dilipau. एक निमिष मात्र टङ्कण दोष अस्ति. अनन्तरं कुर्मः. यदि न भवति अस्तु. गुजराती लोपन अस्ति. अस्तु. सुदक्षिणा दिलीपो इति पश्यन्तु कृपया. अनन्तरं करोमि. सुदक्षिणा दिलीपो पावयन् पवित्रीकृतम् इदं सूचयति यत् आश्रमे मुनयः विधिपूर्वकं यागम् अनुतिष्ठन्ति इति. अर्थात् यत्र तत्र धूमा तत्र एव वह्निः इति व्याप्तिं प्रदर्शयन्तः धूमाः आश्रमस्य हवनं द्योतयति स्म. So there is a Tarka Shastra. It is saying when and when there is a smoke, there is a fire. We assume that when there is a smoke, there can be a fire. So which is not seen by the outside people, but when they see the smoke coming out of the fire, coming out of the ashrama, they believe that there is some sort of a yagna going on in the ashrama. And to do the puja, yaga, the atithayaha tam ashramam agacchati. Arthat yatra tatra iti jatam havanam avalokya atithayaha agacchati sma. Yada te agnau ahutim juhvati tada samita homagnitah अभ्युत्थितः पवित्रः गन्धमयः धूमः वायुना आश्रमं परितः इतस्ततः नीतः सन् सर्वान् पुनाति. So गन्ध पवनः गन्धं स्वीकृत्य इतस्ततः प्रसरति. यदा तस्य प्रसारः भवति इति प्रतिभाति यत् ये अतिथयः आगच्छन्ति तान् पुनाति पवित्रीकरोति इति प्रतिभाति इति कविः वदति. कवेः कल्पना एव. अत्र अभ्युत्थितः इति पदस्य अर्थं किं स्वीकर्तुं शक्यते इति लिखितमस्ति. अत्र अभ्युत्थितः धूमः अभ्यागतं दिलीपं पुनाति. So that smoke coming out of the fire of the yagna is making the Dilipa and Sudakshina purified, pavanam karoti. Ityanena Dilipasya shreyasastvam ahutyagnehe shreshtatvam cha lakshyate. Dilipaha shreshtatamaha naraha asti. Tena karanena yagnasya agnihi api utthaya tasya swagatam kartum agacchati. Iti pratibhati. Vayam पूर्वमेव दृष्टवन्तः तदन्वये शुद्धिमति प्रसूत शुद्धिमत्तरः. दिलीपस्य जन्म पवित्रतरः वंशे जातः, परन्तु दिलीपः पवित्र वंश तत्रापि पवित्रतरः आसीत् इति आदौ एव अस्माभिः दृष्टः. तदन्वये शुद्धिमति प्रसूत शुद्धिमत्तरः. आदर प्रकटनाय अतिथौ समागते अभ्युत्थानम्. When some guests comes, we get up from where we are sitting and go towards them to greet them and to bring them inside and make them sit. And when they are going, we accompany them to the door and we say that again, to come again, and like that. So apruchha iti prachina parampara. So when someone comes, we go and greet them and bring them inside. And when that atithaya goes out, then again we go up to the door to leave them. So this is the asmakam prachina parampara. So here also it relates to when the Dilipa comes, the dhuma
goes to greet him or to make him purified. As simple as that. Ashrama, which was purifying the casual visitors coming towards it by the columns of smoke, indicating the blazing of fires, shaken up by the wind and charged with the order of the offerings. Anvayartham pashyamaha. Abhyuthitagnipishunehi. Prajwalitaihi agnisoochagaihi. Pishunaihi सूचकैहि. पिशुना इत्युक्ते अस्मिन् अर्थे अस्मिन् श्लोके सूचकम् इति अर्थं वयं स्वीकुर्मः. Indicators, Angla bhashayam yada vayam vadamah. Indicators. The pishunam it is an indicator. The smoke is an indicator of fire. It is just like that. Agnihi api abhyuthaya punaha punati iti vaktum ichchati kavihi. Prajwalitanam agninam suchakaihi. Pavanodhutaihi. Vayuna prasutaihi. Kampitaihi. Pavanena uthapitaihi. Was taken up by the smoke. Was spread by the smoke. What is spread by the smoke? Ahuti gandhibihi. What the smoke or the fragrance of the ahuti, what the samidha, what we have been given inside the fire. The fragrance of that ahuti is spreading in all the environment surrounding the ashrama. Ahutihi mantra purvam agno haviksha kshepaha. When they are chanting of the mantras and we are putting one after another thing into the agni. Dhumeihi dhuma samohehi. Smoke. By the smoke. Ashramon mukhan. Ashrama unmukhan. Yatra ashramam prati gantum ishtagan iti. Ye vaktayaha ye vakti gantum ichchati ashramam prati tan. Muni vasatim prati agacchata iti. Atithi abhyagatan agachanti tan. Punanam pavitri kurvanam. Pavitri karoti yaha ashramaha tam. Ashrama which purifies. Ashramam prapat. Vakya Vishleshanam Vibhaktischa. Kriyapadam prapat asmabhi adhyahriyate. Vibhaktihi prasma vibhaktau saha etadapi adhyahriyate. Dvitiya vibhaktau ashramam etadapi adhyartam. Punanam atithin ashramun mukhan. So punanam is a visheshanam. Atithin is a visheshya. Ashramon mukhan is a visheshanam of the atithin. Which type of atithi? Which are ashramon mukhan atithi. Tutiya dhumeihi abhyuthita agnipishuneihi ahuti gandhibihi. Tutiya vibhakto. Idanim vayam akanksha kramena tasya anvayah kurmah. Prapat. Kah prapat saha dilipah prapat. Putra prapat ashramam prapat. Idrisham ashramam prapat punanam. Kan punati punanam punati iti asti. Atithin punati. Kidrishan atithin punati. Ashramon mukhan atithin punati. Kaihi punati dhumeihi. Kidrishaihi dhumeihi ahuti gandhibihi. Punaha kidrishaihi dhumeihi pavanodhuteihi. The smoke which has been taken up by the winds. Punaha kidrishaihi dhumeihi abhyuthita agnipishuneihi. Dhumeihi. So what is the complete anvayah? Abhyuthita agnipishuneihi pavanodhuteihi ahuti gandhibihi dhumeihi. So these are all three are the visheshana of dhumeihi. Ashramon mukhan atithin punanam. Danim ashrama dilipah prapat.
Is there any problem? Everyone understanding the shloka? यदि संदेहः अस्ति चेत् कृपया पृच्छतु. Maybe some words are maybe are liking difficult, but when we are doing the continuous abhyasa, which we are, when we see the recording or the going by the books again and again and again, it will become difficult. It will be easier for us. Like the samasta padam, which can be broken up into two by batches of 2, it will be easier for us to understand. So vyakranamshaha samasan vayam pashyamaha. Abhyuthita agnipishunaih. So at first it becomes like a very difficult thing. What type of demon has come? So now we are breaking up. Abhyuthitaha. Abhitaha utthitaha. So what is the meaning of abhyuthitaha? Abhitaha utthitaha. So arouse, come up by every side. Come up from every side. Abhitaha utthitaha. Abhi iti upasargena saha ud iti dhatu. Abhi तथा उद इति उपसर्गद्वयम् अस्ति. स्था धातोः तप् प्रत्ययः. अभि उद स्था तप् प्रत्ययः. अभ्युत्थिता अग्नयः. अभ्युत्थिताः च ते अग्नयः. इदानीं कर्मधारय समासः. Because this identifies the agnayah. Which type of agnayah? Abhyuthitaः agnayah. Abhyuthita agni pishunaihi. We are adding one more padam, pishunaihi. Abhyuthita agninam pishunaha taihi. Pishunaha is indicators. Suchakani. Taihi. Shashti tatpurusha samasa. Akaranta pullinga tritiya vibhakti bahuvachanam. Avagamyate va? Kleshah nasti khalu. शनै शनै पश्यन्तु. पिशुनैः सूचकैः. These are the indicators. पवनोद्धुतैः. पवनेन उद्धुताः तैः. पवनेन तृतीया विभक्तौ. तो तृतीया तत्पुरुष समास. पवनेन तृतीया विभक्तौ. अतः तृतीया तत्पुरुष समास. उद्धुतः एतदपि तस्य विश्लेषणं कर्तुं शक्यते. उद इति उपसर्गेण सह धू इति धातोः कृतप् प्रत्ययः. राइजिंग अप. उद्धुताः उद्धुतः. कारान्त पुल्लिंग तृतीया विभक्तौ बहुवचनम्. So if you are finding that is too much grammar is involved, you can just leave it up. Just understand the meaning of the shloka and you can go ahead. Don't bother too much about the Vyakaran portion. It is my duty to make you understand regarding the different aspect of the shloka. So I'm going on blabbering about the grammatical portions. So if you are not interested, you can just leave it as it is. No, sir, we are interested. We want to know. No. I mean, if you are finding it difficult to grasp, maybe you have not yet studied the samasa and tadhita and everything. So you may find it difficult to grasp at the first thing. So as and when you are learning the samasa, you can relate this thing to that. I'm not blaming anyone. Okay. There are some grammar portion I need to make you understand the vyapyati of the shabda and everything. That is why I am taking so much of time. Ahuti gandhibihi. Ahuti gandaha. Ahutehe gandaha. Ahutehe. Karanta shabda. Shashti vibhakti. Tari shashti tatpurusha samasa. Ahuti gandhibihi. Ahuti gandaha. Yesham asti iti. Ahuti gandhinaha. तैहि मतु प्रत्यांत शब्दः. आहुति गंधिन इति शब्दः भवति. तद्धितान्त शब्दः. नकारान्त पुल्लिंग तृतीया विभक्तौ बहुवचनम्. आहुति गंधिन इति शब्दः. तथा गुणः अस्य अस्ति गुणिन् इति वयं वदामः. गुणी इति वदामः. तस्य प्रातिपदिकं भवति गुणिन् इति. नकारान्त शब्द. णिनि प्रत्ययः. गुण अधिकम णिनि प्रत्ययः गुणिन् भवति. पुल्लिंगे प्रथमा विभक्तौ गुणी इति भवति रूपम्. आश्रमोन्मुखान्.
उन्मुखः उद्गतं मुखं येषां ते येषां मुखानि उद्गतानि सन्ति उपरि कृतानि सन्ति ते बहुव्रीहि समासः आश्रमोन्मुखान् आश्रमस्य उन्मुखाः तान् षष्ठी तत्पुरुषः अकारांत पुल्लिंग द्वितीया बहुवचनम अतिथीन कारांत पुल्लिंग द्वितीया बहुवचनम आगंतुः गृहागतः अतिथि शब्दः पुनानम अकारांत पुनान शब्दः द्वितीया विभक्तौ एकवचनम पुण्य पवने इति धातोः शानच् प्रत्यांग शब्दः पुनान इति पुण्य पवने अधिकं शानच् प्रत्ययः धूमैः अकारांत धूम शब्दः पुल्लिंग तृतीया विभक्तौ बहुवचनम् प्रापत् पुनः प्र इति उपसर्गेण सह आप्लु इति धातोः कर्तरि लुङ् लकारे परस्मैपदी प्रथम पुरुष एकवचनं रूपम् प्रापत्। अस्तु एतावत् पर्यन्तम् अस्माभिः कृतं वयं स्थगयामः। एतावत् पर्यन्तं कापि शङ्का अस्ति कोऽपि प्रश्नः अस्ति ते पृच्छन्तु अन्यथा वयं समापयामः। भैया शंका नास्ति, लेकिन मेरा नाम ग्रुप में ऐड कर सकते हैं? हाँ, आप मेरा नंबर है आपके पास में? मैंने चैट में भेजा है। अच्छा, चैट में तो मैं नहीं देख पाऊंगा अभी। अस्मिन् समये अहं न कर्तुं शक्नोमि। कोई बात नहीं, लेटर कर सकते हैं, लेकिन ग्रुप हाँ मेरा नंबर है ना, आप देख सकते हैं। मैं एक स्क्रीनशॉट ले लेता हूँ एक बार। ओके ओके, बाद में आपको मैं लिंक भेज दूंगा, ठीक है? हाँ जरूर सर। भैया मुझे भी ऐड करना। तो आपका नंबर मुझे कैसे मिलेगा, कैसे ऐड करूं मैं? सगुना लुहारिया। वो तो आपने बताया, मैंने देखा, लेकिन आपका नंबर नहीं होगा तब ऐड कैसे करूंगा? मैं बोल देती हूँ। अच्छा, एक मिनट में स्टॉप शेयर में स्टॉप रिकॉर्डिंग बंद करता हूँ उसका, ठीक है?